నాలుగవ రోజు హాసంతి శ్యామలాదేవి. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా. ఓం హ్రీం హాసంతి హసితాలాపే మాతంగి పరిచారకే భయ విఘ్న పదాం నాశం కురు కురు టహ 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 హుం ఫట్ స్వాహా.
ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 टः
हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा।
ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 टः
हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा।
ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा। ॐ ह्रीं हासन्ति हसितालापे मातङ्गी परिचारके भयविघ्नपदां नाशं कुरु कुरु टः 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 हुं फट् स्वाहा।